श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। अभीतिरिह यज्जुषां यदवधीरितानां भयाभयविदायिनो जगति यन्निदेशे स्थिताः तदेतततिलङ्घितद्रुहिणशम्भुशक्रादिकं रमासखमधीमहे किमपि रङ्गधुर्यं महः। अभीतिरिह यज्जुषां यदवधीरितानां भयाभयविदायिनो जगति यन्निदेशे स्थिताः तदेतततिलङ्घितद्रुहिणशम्भुशक्रादिकं रमासखमधीमहे किमपि रङ्गधुर्यं महः। दयाशिशिरिताशया मनसि मे सदा जागृयुः श्रियाद्युषितवक्षसः श्रुतमरुद्वृधासैकताः जगद्दुरितघस्मरा जलधिडिम्बडम्भस्पृशः सकृत्प्रणतरक्षणप्रथितसंविदः संविदः यदद्यमितबुद्धिना बहुलमोहभाजा मया गुणग्रथितकायवाङ्मनसवृत्तिवैचित्र्यतः अतर्कितहिताहितक्रमविशेषमारभ्यते तदप्युचितमर्चनं परिगृहाणरङ्गेश्वर मरुत्तरणिपावकत्रिदशनाथकालादयः स्वकृत्यमधिकुर्वते त्वदपराधतो बिभ्यतः महत् किमपि वज्रं उद्यतमिवेति यच्छ्रूयते तरत्यनघतद्भयं यैहतावकस्तावकः भवन्तमिह यस्वधी नियतचेतना चेतनं पनायति नमस्यति स्मरति वक्ति पर्येति वा गुणं कमपि वेत्ति वा तव गुणेश गोपायितुः कदाचन कुतश्चन क्वचन तस्य न स्याद्भयम् स्थिते मनसि विग्रहे गुणिनिधातु साम्ये सति स्मरेदखिलदेहिनं यैह जातु जित्वामजं तयैव खलु सन्धया तमथ दीर्घनिद्रावशं स्वयं विहितसंस्मृतिर्नयसि धाम नैश्रेयसं रमादयितरङ्गभूरमण कृष्ण विष्णो हरे त्रिविक्रमजनार्दन त्रियुगनाथ नारायण इतीव शुभदानि यः पठति नामधेयानि ते न तस्य यमवश्यता नरकपातभीतिः कुतः कदाचिदपि रङ्गभूरसिक यत्र देशे वशी त्वदेकनियताशयस्त्रिदशवन्दितो वर्तते तदक्षततपोवनं तव च राजधानी स्थिरा सुखस्य सुखमास्पदं सुचरितस्य दुर्गं महत् त्रिवर्गपथवर्तिनां त्रिगुणलङ्घनोद्योगिनां द्विषत्प्रमथनार्थिनामपि च रङ्गदृश्योदयाः स्खलत्समयकातरी हरणजागरूकाः प्रभो करग्रहणदीक्षिताः कैवतेन दिव्या गुणाः बिभेति भवभृत् प्रभो त्वदुपदेशतीव्रौषधात् कदद्वरसदुर्विषे बलिशभक्षवत् प्रीयते अपथ्यपरिहारधी विमुखमित्थमाकस्मिकी तमप्यवसरे क्रमादवति वत्सला त्वद्दया अपार्थ इति निश्चितः प्रहरणादियोगस्तव स्वयं वहसि निर्भयस्तदपि रङ्गपृथ्वीधर स्वरक्षणमिवाभवत् प्रणतरक्षणं तावकं यदात्थ परमार्थविन्नियतमन्तरात्मेति ते
लघिष्टसुखसङ्गदैः स्वकृतकर्मनिर्वर्तितैः कळत्रसुतसोदरानुचरबन्धुसम्बन्धिभिः धनप्रभृतिकैरपि प्रचुरभीतिभेदोत्तरैः न बिभ्रति धृतिं प्रभो त्वदनुभूतिभोगार्थिनः न वक्तुमपि शक्यते नरकगर्भवासादिकं वपुश्च बहुधातुकं निपुणचिन्तने तादृशं त्रिविष्टपमुखं तथा दिवि पदस्यते दिव्यतः किमत्र न भयास्पदं भवति रङ्गपृथ्वीपते भवन्ति मुखभेदतो भयनिदानमेव प्रभो शुभाशुभविकल्पिता जगति देशकालादयः इति प्रचुरसाध्वसे मयि दयिष्यसे त्वं न चेत् कयित्थमनुकम्पिता त्वदनुकम्पनीयश्च कः सकृत्प्रपदनस्पृशामभयदाननित्यव्रती न च द्विरभिभाषसे त्वमिति विश्रुतस्वोक्तितः यथोक्तकरणं विदुस्तव तु यातु धानादयः कथं विथतमस्तु तत् कृपणसार्वभौमे मयि अनुक्षणसमुत्थिते दुरितवारिधौ दुस्तरे यदि क्वचन निष्कृतिर्भवति सापि दोषाविला तदित्थमगतौ मयि प्रतिविधानमाधीयतां स्वबुद्धिपरिकल्पितं किमपि रङ्गधुर्यत्वया विषादबहुलादहं विषयनिर्जितो दुर्जयात् बिभेमि वृजिनोत्तरस्त्वदनुभूतिविच्छेदतः मया नियतनाथवानयमिति त्वमर्थापयन् दयाधनजगत्पते दयितरङ्गसंरक्ष मां निसर्गनिरनिष्टता तव निरम्मसश्रूयते ततस्त्रियुगसृष्टिवद्भवति संहृतिः क्रीडितं तथापि शरणागतप्रणयभङ्गभीतो भवान् मदिष्टमिह यद्भवेत् किमपि मास्मतज्जीहपत् कयाधुसुतवायसद्विरतपुङ्गवद्रौपदी विभीषणभुजङ्गमव्रजगणाम्बरीशादयः भवत्पदसमाश्रिता भयविमुक्तिमापुर्यथा लभेमहि तथा वयं सपति रङ्गनाथ त्वया भयं शमय रङ्गधाम्यनितराभिलाषस्पृशां श्रियं बहुलय प्रभो श्रितविपक्षमुन्मूलय स्वयं समुदितं वपुस्तव निशामयन्तः सदा वयं त्रिदश निर्वृतिं भुवि मुकुन्द विन्देमहि श्रियः परिवृडे त्वयि श्रितजनस्य संरक्षके सदद्भुतगुणो दधाविति समर्पितोऽयं भरः प्रतिक्षणमतः परं प्रथय रङ्गधामादिषु प्रभुत्वमनुपाधिकं प्रथितहेतिभिर्हेतिभिः कलिप्रणिधिलक्षणैः कलितशाक्यलोकायतैः तुरुष्कयवनादिभिर्जगति जृम्भमाणं भयं प्रकृष्टनिजशक्तिभिः प्रसभमायुधैः पञ्चभिः क्षितित्रिदशरक्षकैः क्षपय रङ्गनाथ क्षणात् दितिप्रभवदेहविद्दहनसोमसूर्यात्मकं तमः प्रमथनं प्रभो समुदितास्त्रवृन्दं स्वतः स्ववृत्तिवशवर्तितत्रिदशवृत्तिचक्रं पुनः प्रवर्तयतु धाम्नि ते महति धर्मचक्रस्थितिं मनुप्रभृतिमानिते महति रङ्गधामादिके धनुप्रभवदारुणैर्दरमुदीर्यमाणं परैः प्रकृष्टगुणकश्रिया वसुधया च सन्दुक्षितः प्रयुक्तकरुणो दधिः प्रशमयस्व शक्त्या स्वयं
भुजङ्गमविहङ्गमप्रवरसैन्यनाथाः प्रभो तथैव कुमुदादयो नगरगोपुरद्वारपाः अचिन्त्यबलविक्रमास्त्वमिव रङ्गसंरक्षकाः जितं त इति वादिनो जगदनुग्रहे जाग्रतो विधिस्त्रिपुरमर्दनस्त्रिदशपुङ्गवः पावकः यमप्रभृतयोऽपि यद्विमतरक्षणेन क्षमाः रिरक्षिषति यत्र च प्रतिभयं न किञ्चित् क्वचित् स नः प्रतिभटान् प्रभो शमय रङ्गधामादिषु सकैडबतमोरविर्मधुपरागजञ्झामरुत् हिरण्यगिरिदारणस्त्रुटितकालनेमिद्रुमः किमत्र बहुना भजत् भवपयोधिमुष्टिन्धयः त्रिविक्रमभवत्क्रमः क्षिपतु मंशुरङ्गद्विषः यतिप्रवरभारती रसभरेण नीतं वयः प्रफुल्लपलितं शिरः परमिह क्षमं प्रार्थये निरस्तरिपुसम्भवे क्वचन रङ्गमुख्ये विभो परस्परहितैषिणां परिसरेषु मं वर्तय यतिप्रवरभारती रसभरेण नीतं वयः प्रफुल्लपलितं शिरः परमिह क्षमं प्रार्थये निरस्तरिपुसम्भवे क्वचन रङ्गमुख्ये विभो परस्परहितैषिणां परिसरेषु मं वर्तय प्रबुद्धगुरुवीक्षणप्रथितवेङ्कटेशोद्भवा इमामभयसिद्धये पठतरङ्गभर्तुस्तुतिं भयं त्यजत भद्रमित्यभिदधत् स वः केशवः स्वयं घनघृणानिधिर्गुणगणेन गोपायति प्रबुद्धगुरुवीक्षणप्रथितवेङ्कटेशोद्भवा इमामभयसिद्धये पठतरङ्गभर्तुस्तुतिं भयं त्यजत भद्रमित्यभिदधत् स वः केशवः स्वयं घनघृणानिधिर्गुणगणेन गोपायति कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।